श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिपन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चपञ्चाशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र वयम् आदौ तावत् छद अपवारणे इति कैश्चित् अत्र धातुः पठ्यते इति पठितवन्तः। तदनन्तरं लाभप्रेरणे व्रणगात्रविचूर्णने ततः वर्णक्रियाविस्तारगुणवचनेषु एतान् धातून् पठितवन्तः। ततः गणसूत्रं पठितं बहुलमेतन्निदर्शनम् इति। नाम एतादृशानाम् अदन्तानां धातूनां प्रयोगम् आश्रित्य तत्र बहुलत्वेन प्रयोगः कर्तुं शक्यते। बहुलत्वेन एतादृशाः अन्येपि धातवः द्रष्टव्याः अवगन्तव्याः इति भावः। ततः एतत् सूत्रस्य एव परिणामरूपत्वेन अन्यधातवः पठिताः पर्णहरितभावे विष्कदर्शने क्षिपप्रेरणे वसनिवासे तुत्थ आवरणे इति। एते धातवः तत्र पठिताः। किमिति चेत् गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अथवा व्याख्यापङ्क्तयः सर्वाः परिमिताः एव पठिताः, ताः सर्वाः अपि पठामि। बहुलमेतन्निदर्शनं गणसूत्रमिदम् एतेषां कथादीनाम् अदन्तानां निदर्शनं पाठ इत्यर्थः। तदाह अदन्तेति बहुलग्रहणस्य फलमाह बाहुलकादिति अपपर्णदिति अग्लोपित्वान्नसन्वत्वम् इति भावः। क्षिपप्रेरणे क्षिपयति अग्लोपस्य स्थानिवत्वान्न गुणः एवमग्रेऽपि वसनिवासे ततः वसयति अदन्तत्वान्नोपधावृद्धिः इति। एतावत् पर्यन्तः च व्याख्यागतः भागः अस्माभिः पठितः। अयम् अस्माकं क्रमे पञ्चपञ्चाशः पाठः चुरादिप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् षट्पञ्चाशः पाठः अस्माकं क्रमे चुरादिप्रकरणस्यास्य आरब्धो भवति। व्याख्याता कथयति, आन्दोलयतीत्यादौ अदन्तत्वेन अग्लोपित्वान् न उपधा ह्रस्वः। तदेव मूले उक्तं खलु, किम् एवम् आन्दोलयति, प्रेङ्खोलयति, विडम्बयति, अवधीरयति इत्यादि एवं खलु। तत्र अयं कथयन्नस्ति। तत्र नाम तदेव अदन्तत्वेन, नाम अदन्ताः एते सर्वे धातवः ग्राह्याः। अग्लोपित्वात्, नाम अग्लोपित्वम् अत्र सिद्ध्यति, नोपधः ह्रस्वः एवं खलु। सन्वल्लघुनि चम्परेण ग्लोपे इत्यनेन इति भावः। कथयति, तदेवं बहुलमेतन्निदर्शनम् इत्यस्य कथादि अदन्तविषयत्वम् उक्त्वा मतान्तरमाह। अस्तु, मतान्तरं यदस्ति तद् वयं पश्चात् पश्यामः। आदौ कानिचन यानि रूपाणि मूले प्रदत्तानि वर्तन्ते तानि तेषाम् अपि सर्वेषु लकारेषु रूपाणि कथयामः। तत्र आदौ आन्दोलयति इति वर्तते, एवं खलु। तद् आन्दोल इत्येतस्य अदन्तत्वेन धातुत्वं स्वीक्रियते। त्वतः णिच् अल्लोपे च सति आन्दोली इति धातुः सिद्धः भवति। अत्र लटिपरस्मैपदपक्षे आन्दोलयति, आन्दोलयतः, आन्दोलयन्ति, आन्दोलयसि, आन्दोलयथः, आन्दोलयथ, आन्दोलयामि, आन्दोलयावः, आन्दोलयामः। आत्मनेपदपक्षे आन्दोलयते, आन्दोलयेते, आन्दोलयन्ते, आन्दोलयसे, आन्दोलयेथे, आन्दोलयध्वे, आन्दोलये, आन्दोलयावहे, आन्दोलयामहे। ततः
लिटि परस्मैपदपक्षे आन्दोलयाञ्चकार आन्दोलयाञ्चकृतुः आन्दोलयाञ्चक्रुः आन्दोलयाञ्चकर्थ आन्दोलयाञ्चकृतुः आन्दोलयाञ्चक्र आन्दोलयाञ्चकार आन्दोलयाञ्चकृव आन्दोलयाञ्चकृम भुवि लिटि आन्दोलयां बभूव आन्दोलयां बभूवतुः आन्दोलयां बभूवुः आन्दोलयां बभूविथ आन्दोलयां बभूवथुः आन्दोलयां बभूव आन्दोलयां बभूव आन्दोलयां बभूविव आन्दोलयां बभूविम असिलिटि आन्दोलयामास आन्दोलयामासतुः आन्दोलयामासुः आन्दोलयामासिथ आन्दोलयामासथुः आन्दोलयामास आन्दोलयामास आन्दोलयामासिव आन्दोलयामासिम ततः आत्मनेपदपक्षे आन्दोलयाञ्चक्रे आन्दोलयाञ्चक्राते आन्दोलयाञ्चक्रिरे आन्दोलयाञ्चकृषे आन्दोलयाञ्चक्राथे आन्दोलयाञ्चकृड्वे आन्दोलयाञ्चक्रे आन्दोलयाञ्चकृवहे आन्दोलयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे आन्दोलयिता आन्दोलयितारौ आन्दोलयितारः आन्दोलयितासि आन्दोलयितास्थः आन्दोलयितास्था आन्दोलयितास्मि आन्दोलयितास्वः आन्दोलयितास्मः ततः आत्मनेपदपक्षे आन्दोलयिता आन्दोलयितारौ आन्दोलयितारः आन्दोलयितासे आन्दोलयितासाथे आन्दोलयिताध्वे आन्दोलयिताहे आन्दोलयितास्वहे आन्दोलयितास्महे ततः लृटि परस्मैपदपक्षे आन्दोलयिष्यति आन्दोलयिष्यतः आन्दोलयिष्यन्ति आन्दोलयिष्यसि आन्दोलयिष्यथः आन्दोलयिष्यथ आन्दोलयिष्यामि आन्दोलयिष्यावः आन्दोलयिष्यामः आत्मनेपदपक्षे आन्दोलयिष्यते आन्दोलयिष्येते आन्दोलयिष्यन्ते आन्दोलयिष्यसे आन्दोलयिष्येथे आन्दोलयिष्यध्वे आन्दोलयिष्ये आन्दोलयिष्यावहे आन्दोलयिष्यामहे ततः लोटि परस्मैपदपक्षे आन्दोलयतु आन्दोलयत्तात् आन्दोलयत्तम् आन्दोलयताम् आन्दोलयन्तु आन्दोलय आन्दोलयतात् आन्दोलयत्तम् आन्दोलयत आन्दोलयानि आन्दोलयाव आन्दोलयाम आत्मनेपदपक्षे आन्दोलयताम् आन्दोलयेताम् आन्दोलयन्ताम् आन्दोलयस्व आन्दोलयेथाम् आन्दोलयध्वम् आन्दोलये आन्दोलयावहि आन्दोलयामहि ततः लङि परस्मैपदपक्षे आन्दोलयत् आन्दोलयताम् आन्दोलयन् आन्दोलयः आन्दोलयतम् आन्दोलयत आन्दोलयम् आन्दोलयाव आन्दोलयाम आत्मनेपदपक्षे आन्दोलयत आन्दोलयेताम् आन्दोलयन्त आन्दोलयथाः आन्दोलयेथाम् आन्दोलयध्वम् आन्दोलये आन्दोलयावहि आन्दोलयामहि विधिलिङि परस्मैपदपक्षे आन्दोलयेत् आन्दोलयेताम् आन्दोलयेयुः आन्दोलयेः आन्दोलयेतम् आन्दोलयेत आन्दोलयेयम् आन्दोलयेव आन्दोलयेम आत्मनेपदपक्षे आन्दोलयेत आन्दोलयेयाताम् आन्दोलयेरन् आन्दोलयेथाः आन्दोलयेयाथाम् आन्दोलयेध्वम् आन्दोलयेय आन्दोलयेवहि आन्दोलयेमहि ततः आशीलिङि परस्मैपदपक्षे आन्दोल्यात् आन्दोल्यास्ताम् आन्दोल्यासुः आन्दोल्याः आन्दोल्यास्तम् आन्दोल्यास्त आन्दोल्यासम् आन्दोल्यास्व आन्दोल्यास्म आत्मनेपदपक्षे आन्दोलयिषीष्ट आन्दोलयिषीयास्ताम् आन्दोलयिषीरन् आन्दोलयिषीष्ठाः आन्दोलयिषीयास्थाम् आन्दोलयिषीढ्वम् आन्दोलयिषीय आन्दोलयिषीवहि आन्दोलयिष्यिमहि ततः लुङि परस्मैपदपक्षे आन्दुदोलत् आन्दुदोलताम् आन्दुदोलन् आन्दुदोलः आन्दुदोलतम् आन्दुदोलत आन्दुदोलम् आन्दुदोलाव आन्दुदोलाम आत्मनेपदपक्षे आन्दुदोलत आन्दुदोलेताम् आन्दुदोलन्त आन्दुदोलथाः आन्दुदोलेथाम् आन्दुदोलध्वम् आन्दुदोले आन्दुदोलावहि आन्दुदोलामहि लृङि परस्मैपदपक्षे आन्दोलयिष्यत् आन्दोलयिष्यताम् आन्दोलयिष्यन् आन्दोलयिष्यः आन्दोलयिष्यतम् आन्दोलयिष्यत आन्दोलयिष्यम् आन्दोलयिष्याव आन्दोलयिष्याम आत्मनेपदपक्षे आन्दोलयिष्यत आन्दोलयिष्येताम् आन्दोलयिष्यन्त आन्दोलयिष्यथाः आन्दोलयिष्येथाम् आन्दोलयिष्यध्वम् आन्दोलयिष्ये आन्दोलयिष्यावहि आन्दोलयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति अग्रे प्रेङ्खोलयति इति उक्तं मूले अत्र प्रेङ्खोल इति शब्दः स्वीक्रियते एते व्यावहारिकाः शब्दाः एव परन्तु अस्य गणस्य धातुपाठ अस्य गणस्य तदेव बहुलमेतन्निदर्शनम् इत्येतत् पुरस्कृत्य अत्र एतेषामपि सिद्धिः भवति
प्रेङ्खोलयति इत्यादीनां। तत्र णिचि अलोपे च सति प्रेङ्खोलि इति धातुः निन्तः सिद्धः भवति। अस्य लटि परस्मैपदपक्षे प्रेङ्खोलयति प्रेङ्खोलयतः प्रेङ्खोलयन्ति प्रेङ्खोलयसि प्रेङ्खोलयथः प्रेङ्खोलयथ प्रेङ्खोलयामि प्रेङ्खोलयावः प्रेङ्खोलयामः। आत्मनेपदपक्षे प्रेङ्खोलयते प्रेङ्खोलयेते प्रेङ्खोलयन्ते प्रेङ्खोलयसे प्रेङ्खोलयेथे प्रेङ्खोलयेथे प्रेङ्खोलयध्वे प्रेङ्खोलये प्रेङ्खोलयावहि प्रेङ्खोलयावहे प्रेङ्खोलयामहे। लिटि परस्मैपदपक्षे प्रेङ्खोलयाञ्चकार प्रेङ्खोलयाञ्चक्रतुः प्रेङ्खोलयाञ्चक्रुः प्रेङ्खोलयाञ्चकर्थ प्रेङ्खोलयाञ्चक्रतुः प्रेङ्खोलयाञ्चकार चक्र प्रेङ्खोलयाञ्चकार प्रेङ्खोलयाञ्चकर प्रेङ्खोलयाञ्चक्रुव प्रेङ्खोलयाञ्चक्रुम। भुविलिटि प्रेङ्खोलयां बभूव प्रेङ्खोलयां बभूवतुः प्रेङ्खोलयां बभूवुः प्रेङ्खोलयां बभूविथ प्रेङ्खोलयां बभूवथुः प्रेङ्खोलयां बभूव प्रेङ्खोलयां बभूव प्रेङ्खोलयां बभूविव प्रेङ्खोलयां बभूविम। असिलिटि प्रेङ्खोलयामास प्रेङ्खोलयामासतुः प्रेङ्खोलयामासुः प्रेङ्खोलयामासिथ प्रेङ्खोलयामासथुः प्रेङ्खोलयामास प्रेङ्खोलयामास प्रेङ्खोलयामासिव प्रेङ्खोलयामासिम। ततः लुटि परस्मैपदपक्षे प्रेङ्खोलयिता प्रेङ्खोलयिता क्षन्तव्यः। लिटि आत्मनेपदपक्षे अपि वदामः। प्रेङ्खोलयाञ्चकार प्रेङ्खोलयाञ्चक्रतुः प्रेङ्खोलयाञ्चक्रुः नैव प्रेङ्खोलयाञ्चक्रे प्रेङ्खोलयाञ्चक्राते प्रेङ्खोलयाञ्चक्रिरे प्रेङ्खोलयाञ्चकृषे प्रेङ्खोलयाञ्चकृढ्वे प्रेङ्खोलयाञ्चकृषे प्रेङ्खोलयाञ्चक्राथे प्रेङ्खोलयाञ्चकृढ्वे प्रेङ्खोलयाञ्चक्रे प्रेङ्खोलयाञ्चक्रिवहे प्रेङ्खोलयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे प्रेङ्खोलयिता प्रेङ्खोलयितारौ प्रेङ्खोलयितारः प्रेङ्खोलयितासि प्रेङ्खोलयितास्थः प्रेङ्खोलयितास्थः प्रेङ्खोलयितास्मि प्रेङ्खोलयितास्वः प्रेङ्खोलयितास्मः। आत्मनेपदपक्षे प्रेङ्खोलयिता प्रेङ्खोलयितारौ प्रेङ्खोलयितारः प्रेङ्खोलयितासे प्रेङ्खोलयितासाथे प्रेङ्खोलयिताध्वे प्रेङ्खोलयिताहे प्रेङ्खोलयितास्वहे प्रेङ्खोलयितास्महे। ततः लृटि परस्मैपदपक्षे प्रेङ्खोलयिष्यति प्रेङ्खोलयिष्यतः प्रेङ्खोलयिष्यन्ति प्रेङ्खोलयिष्यसि प्रेङ्खोलयिष्यथः प्रेङ्खोलयिष्यथः प्रेङ्खोलयिष्यामि प्रेङ्खोलयिष्यावः प्रेङ्खोलयिष्यामः। आत्मनेपदपक्षे प्रेङ्खोलयिष्यते प्रेङ्खोलयिष्येते प्रेङ्खोलयिष्यन्ते प्रेङ्खोलयिष्यसे प्रेङ्खोलयिष्येथे प्रेङ्खोलयिष्यध्वे प्रेङ्खोलयिष्ये प्रेङ्खोलयिष्यावहे प्रेङ्खोलयिष्यामहे। ततः लोटि परस्मैपदपक्षे प्रेङ्खोलयतु प्रेङ्खोलयतात् प्रेङ्खोलयतां प्रेङ्खोलयन्तु प्रेङ्खोलय प्रेङ्खोलयतात् प्रेङ्खोलयतं प्रेङ्खोलयत प्रेङ्खोलयानि प्रेङ्खोलयाव प्रेङ्खोलयाम। आत्मनेपदपक्षे प्रेङ्खोलयतां प्रेङ्खोलयेतां प्रेङ्खोलयन्तां प्रेङ्खोलयस्व प्रेङ्खोलयस्व प्रेङ्खोलयेथां प्रेङ्खोलयध्वं प्रेङ्खोलयै प्रेङ्खोलयावहै प्रेङ्खोलयामहि। ततः लुङि परस्मैपदपक्षे अप्रेङ्खोलयत् अप्रेङ्खोलयताम् अप्रेङ्खोलयन् अप्रेङ्खोलयः अप्रेङ्खोलयतम् अप्रेङ्खोलयत अप्रेङ्खोलयम् अप्रेङ्खोलयाव अप्रेङ्खोलयाम। आत्मनेपदपक्षे अप्रेङ्खोलयत अप्रेङ्खोलयेताम् अप्रेङ्खोलयन्त अप्रेङ्खोलयथाः अप्रेङ्खोलयथाम् अप्रेङ्खोलयध्वम् अप्रेङ्खोलये अप्रेङ्खोलयावहि अप्रेङ्खोलयामहि। ततः विधिलिङि परस्मैपदपक्षे प्रेङ्खोलयेत् प्रेङ्खोलयेतां प्रेङ्खोलयेयुः प्रेङ्खोलयेः प्रेङ्खोलयेतं प्रेङ्खोलयेत प्रेङ्खोलयेयं प्रेङ्खोलयेव प्रेङ्खोलयेम। आत्मनेपदपक्षे प्रेङ्खोलयेत प्रेङ्खोलयेयातां प्रेङ्खोलयेरन् प्रेङ्खोलयेथाः प्रेङ्खोलयेयाथां प्रेङ्खोलयेध्वं प्रेङ्खोलयेय प्रेङ्खोलयेवहि प्रेङ्खोलयेमहि। ततः आशीलिङि परस्मैपदपक्षे प्रेङ्खोल्यात् प्रेङ्खोल्यास्तां प्रेङ्खोल्यासुः प्रेङ्खोल्याः प्रेङ्खोल्यास्तां प्रेङ्खोल्यास्ता प्रेङ्खोल्यास्तं प्रेङ्खोल्यास्त प्रेङ्खोल्यासं प्रेङ्खोल्यास्व प्रेङ्खोल्यास्म। आत्मनेपदपक्षे प्रेङ्खोलयिषीष्ट प्रेङ्खोलयिषीयास्तां प्रेङ्खोलयिषीरन् प्रेङ्खोलयिषीष्ठाः प्रेङ्खोलयिषीयास्थां प्रेङ्खोलयिषीढ्वं प्रेङ्खोलयिषीय प्रेङ्खोलयिषीवहि प्रेङ्खोलयिषीमहि
इति इमानि अत्र रूपाणि भवन्ति। ततः लुङि परस्मैपदपक्षे अपिप्रेङ्खोलत् अपिप्रेङ्खोलताम् अपिप्रेङ्खोलन् अपिप्रेङ्खोलः अपिप्रेङ्खोलताम् खोलतम् अपिप्रेङ्खोलत अपिप्रेङ्खोलम् अपिप्रेङ्खोलाव अपिप्रेङ्खोलाम। आत्मनेपदपक्षे अपिप्रेङ्खोलत अपिप्रेङ्खोलेताम् अपिप्रेङ्खोलन्त अपिप्रेङ्खोलथाः अपिप्रेङ्खोलेथाम् अपिप्रेङ्खोलध्वम् अपिप्रेङ्खोले अपिप्रेङ्खोलावहि अपिप्रेङ्खोलामहि। ततः लृङि परस्मैपदपक्षे अप्रेङ्खोलयिष्यत् अप्रेङ्खोलयिष्यताम् अप्रेङ्खोलयिष्यत अप्रेङ्खोलयिष्यन् अप्रेङ्खोलयिष्यः अप्रेङ्खोलयिष्यतम् अप्रेङ्खोलयिष्यत अप्रेङ्खोलयिष्यम् अप्रेङ्खोलयिष्याव अप्रेङ्खोलयिष्याम। आत्मनेपदपक्षे अप्रेङ्खोलयिष्यत अप्रेङ्खोलयिष्येताम् अप्रेङ्खोलयिष्यध्वम्। क्षन्तव्यः, पुनः वदामि। अप्रेङ्खोलयिष्यत अप्रेङ्खोलयिष्येताम् अप्रेङ्खोलयिष्यन्त अप्रेङ्खोलयिष्यः अप्रेङ्खोलयिष्यथाः अप्रेङ्खोलयिष्येथाम् अप्रेङ्खोलयिष्यध्वम् अप्रेङ्खोलयिष्ये अप्रेङ्खोलयिष्यावहि अप्रेङ्खोलयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे विडम्बयति इत्युक्तम्। एवं खलु, अत्रापि विडम्ब इति अकारान्तः धातुः बहुलमेतन्निदर्शनम् एतद् गणसूत्रं पुरस्कृत्य स्वीकर्तुं शक्यते। प्रयोगानुरोधेन णिचि अल्लोपे च सति विडम्बि इति धातुः अत्र भवति। अस्य लटिपरस्मैपदपक्षे विडम्बयति विडम्बयतः विडम्बयन्ति विडम्बयसि विडम्बयथः विडम्बयथ विडम्बयामि विडम्बयावः विडम्बयामः। आत्मनेपदपक्षे विडम्बयते विडम्बयेते विडम्बयन्ते विडम्बयसे विडम्बयेथे विडम्बयध्वे विडम्बये विडम्बयावहे विडम्बयामहे। ततः लिटि परस्मैपदपक्षे विडम्बयाञ्चकार विडम्बयाञ्चक्रतुः विडम्बयाञ्चक्रुः विडम्बयाञ्चकर्थ विडम्बयाञ्चक्रतुः विडम्बयाञ्चक्र विडम्बयाञ्चकार विडम्बयाञ्चकर विडम्बयाञ्चकृ विडम्बयाञ्चकृम। भूयिलिटि विडम्बयाम्बभूव विडम्बयाम्बभूवतुः विडम्बयाम्बभूवुः विडम्बयाम्बभूविध विडम्बयाम्बभूवथुः विडम्बयाम्बभूव विडम्बयाम्बभूव विडम्बयाम्बभूविव विडम्बयाम्बभूविम। असिलिटि विडम्बयामास विडम्बयामासतुः विडम्बयामासुः विडम्बयामासिथ विडम्बयामासतुः विडम्बयामास विडम्बयामास विडम्बयामासिव विडम्बयामासिम। ततः आत्मनेपदपक्षे विडम्बयाञ्चक्रे विडम्बयाञ्चक्राते विडम्बयाञ्चक्रिरे विडम्बयाञ्चकृषे विडम्बयाञ्चक्राथे विडम्बयाञ्चकृड्ढे विडम्बयाञ्चक्रे विडम्बयाञ्चकृवहे विडम्बयाञ्चकृमहे। ततः तत्र लुटि परस्मैपदपक्षे विडम्बयिता विडम्बयितारौ विडम्बयितारः विडम्बयितासि विडम्बयितास्थः विडम्बयितास्था विडम्बयितास्मि विडम्बयितास्वः विडम्बयितास्मः। आत्मनेपदपक्षे विडम्बयिता विडम्बयितारौ विडम्बयितारः विडम्बयितासे विडम्बयितासाथे विडम्बयिताध्वे विडम्बयिताहे विडम्बयितास्वहे विडम्बयितास्महे। लृटि परस्मैपदपक्षे विडम्बयिष्यति विडम्बयिष्यतः विडम्बयिष्यन्ति विडम्बयिष्यसि विडम्बयिष्यथः विडम्बयिष्यथ विडम्बयिष्यामि विडम्बयिष्यावः विडम्बयिष्यामः। आत्मनेपदपक्षे विडम्बयिष्यते विडम्बयिष्येते विडम्बयिष्यन्ते विडम्बयिष्यसे विडम्बयिष्येथे विडम्बयिष्यध्वे विडम्बयिष्ये विडम्बयिष्यावहे विडम्बयिष्यामहे। ततः लोटि परस्मैपदपक्षे विडम्बयतु विडम्बयतात् सत्यं विडम्बयतु विडम्बयतात् विडम्बयतां विडम्बयन्तु विडम्बय विडम्बयतात् विडम्बयतं विडम्बयत विडम्बयानि विडम्बयाव विडम्बयाम। आत्मनेपदपक्षे विडम्बयतां विडम्बयेतां विडम्बयन्तां विडम्बयस्व विडम्बयेथां विडम्बयध्वं विडम्बयै विडम्बयावहै विडम्बयामहै। ततः लङि परस्मैपदपक्षे अविडम्बयत् अविडम्बयताम् अविडम्बयन् अविडम्बयः अविडम्बयत अविडम्बयतम् अविडम्बयत अविडम्बयम् अविडम्बयाव अविडम्बयाम। आत्मनेपदपक्षे अविडम्बयत अविडम्बयेताम् अविडम्बयन्त अविडम्बयथाः अविडम्बयेथाम् अविडम्बयध्वम् अविडम्बये अविडम्बयावहि अविडम्बयामहि। ततः विलिङि परस्मैपदपक्षे विडम्बयेत् विडम्बयेतां विडम्बयेयुः विडम्बयेः विडम्बयेतं विडम्बयेत विडम्बयेयं विडम्बयेव विडम्बयेम। आत्मनेपदपक्षे विडम्बयेत विडम्बयेयातां विडम्बयेरन् विडम्बयेथाः विडम्बयेयाथां विडम्बयेध्वम्
विडम्बयेय विडम्बयेव हि विडम्बयेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे विडम्ब्यात् विडम्ब्यास्तां विडम्ब्यासुः विडम्ब्याः विडम्ब्यास्तं विडम्ब्यास्त विडम्ब्यासं विडम्ब्यास्व विडम्ब्यास्म आत्मनेपदपक्षे विडम्बयीषीष्ठ विडम्बयीषीयास्तां विडम्बयीषीरन् विडम्बयीषीष्ठाः विडम्बयीषीयास्थां विडम्बयीषीध्वं विडम्बयीषीय विडम्बयीषीव हि विडम्बयीषीमहि। लुङि परस्मैपदपक्षे अविविडम्बत् अविविडम्बताम् अविविडम्बन् अविविडम्बः अविविडम्बतम् अविविडम्बत अविविडम्बन् अविविडम्बाव अविविडम्बाम आत्मनेपदपक्षे अविविडम्बत अविविडम्बेताम् अविविडम्बन्त अविविडम्बथाः अविविडम्बेथाम् अविविडम्बध्वम् अविविडम्बे अविविडम्बावहि अविविडम्बामहि। ततः लृटि परस्मैपदपक्षे क्षन्तव्यः लृङि परस्मैपदपक्षे अविडम्बयिष्यत् अविडम्बयिष्यताम् अविडम्बयिष्यन् अविडम्बयिष्यः अविडम्बयिष्यतम् अविडम्बयिष्यत अविडम्बयिष्यम् अविडम्बयिष्याव अविडम्बयिष्याम आत्मनेपदपक्षे अविडम्बयिष्यत अविडम्बयिष्येताम् अविडम्बयिष्यन्त अविडम्बयिष्यथाः अविडम्बयिष्येथाम् अविडम्बयिष्यध्वम् अविडम्बयिष्ये अविडम्बयिष्यावहि अविडम्बयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे उक्तम् अवधीरयति इत्यादि। तत्र अवधीर इत्येतस्य अदन्तत्वेन धातुत्वं पुरस्कृत्य णिचि सति धातुत्वं च बहुलमेतन्निदर्शनमिति पुरस्कृत्य णिचि सति अल्लोपे अवधीरि इति धातुः सिद्धः भवति। अतः अत्र लटि परस्मैपदपक्षे अवधीरयति अवधीरयतः अवधीरयन्ति अवधीरयसि अवधीरयथः अवधीरयथ अवधीरयामि अवधीरयावः अवधीरयामः आत्मनेपदपक्षे अवधीरयते अवधीरयेते अवधीरयन्ते अवधीरयसे अवधीरयेथे अवधीरयध्वे अवधीरये अवधीरयावहे अवधीरयामहे। लिटि परस्मैपदपक्षे अवधीरयाञ्चकार अवधीरयाञ्चक्रतुः अवधीरयाञ्चक्रुः अवधीरयाञ्चकर्थ अवधीरयाञ्चक्रतुः अवधीरयाञ्चक्र अवधीरयाञ्चकार अवधीरयाञ्चक्र अवधीरयाञ्चक्रुव अवधीरयाञ्चक्रुम। ततः भुविलिटि अवधीरयां बभूव अवधीरयां बभूवतुः अवधीरयां बभूवुः अवधीरयां बभूविथ अवधीरयां बभूवथुः अवधीरयां बभूव अवधीरयां बभूव अवधीरयां बभूविव अवधीरयां बभूविम। असिलिटि अवधीरयामास अवधीरयामासतुः अवधीरयामासुः अवधीरयामासिथ अवधीरयामासथुः अवधीरयामास अवधीरयामास अवधीरयामासिव अवधीरयामासिम। आत्मनेपदपक्षे अवधीरयाञ्चक्रे अवधीरयाञ्चक्राते अवधीरयाञ्चक्रिरे अवधीरयाञ्चकृषे अवधीरयाञ्चक्राथे अवधीरयाञ्चकृध्वे अवधीरयाञ्चक्रे अवधीरयाञ्चकृवहे अवधीरयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे अवधीरयिता अवधीरयितारौ अवधीरयितारः अवधीरयितासि अवधीरयितास्थः अवधीरयितास्थ अवधीरयितास्मि अवधीरयितास्वः अवधीरयितास्मः। आत्मनेपदपक्षे अवधीरयिता अवधीरयितारौ अवधीरयितारः अवधीरयितासे अवधीरयितासाथे अवधीरयिताध्वे अवधीरयिताहे अवधीरयितास्वहे अवधीरयितास्महे। लृटि परस्मैपदपक्षे अवधीरयिष्यति अवधीरयिष्यतः अवधीरयिष्यन्ति अवधीरयिष्यसि अवधीरयिष्यथः अवधीरयिष्यथ अवधीरयिष्यामि अवधीरयिष्यावः अवधीरयिष्यामः। आत्मनेपदपक्षे अवधीरयिष्यते अवधीरयिष्येते अवधीरयिष्यन्ते अवधीरयिष्यसे अवधीरयिष्येथे अवधीरयिष्यध्वे अवधीरयिष्ये अवधीरयिष्यावहे अवधीरयिष्यामहे। लोटि परस्मैपदपक्षे अवधीरयतु अवधीरयतात् अवधीरयताम् अवधीरयन्तु अवधीरय अवधीरयतात् अवधीरयतम् अवधीरयत अवधीरयम् अवधीरयाणि अवधीरयाव अवधीरयाम। आत्मनेपदपक्षे अवधीरयताम् अवधीरयेताम् अवधीरयन्ताम् अवधीरयस्व अवधीरयेथाम् अवधीरयध्वम् अवधीरये अवधीरयावहि अवधीरयामहि। ततः लङि परस्मैपदपक्षे आवधीरयत् आवधीरयताम् आवधीरयन् आवधीरयः आवधीरयतम् आवधीरयत आवधीरयम् आवधीरयाव आवधीरयाम। आत्मनेपदपक्षे आवधीरयत आवधीरयेताम् आवधीरयन्त आवधीरयथाः आवधीरयेथाम् आवधीरयध्वम्
आवधीरये आवधीरयावहि आवधीरयामहि ततः विद्रिङि परस्मैपदपक्षे अवधीरयेत् अवधीरयेताम् अवधीरयेरन् नैव अवधीरयेत् अवधीरयेताम् अवधीरयेयुः अवधीरयेः अवधीरयेतम् अवधीरयेत अवधीरयेयम् अवधीरयेव अवधीरयेम आत्मनेपदपक्षे अवधीरयेत अवधीरयेयाताम् अवधीरयेरन् अवधीरयेथाः अवधीरयेयाथाम् अवधीरयेध्वम् अवधीरयेय अवधीरयेवहि अवधीरयेमहि ततः आशीर्लिङ्गि परस्मैपदपक्षे अवधीर्यात् अवधीर्यास्ताम् अवधीर्यासुः अवधीर्याः अवधीर्यास्तम् अवधीर्यास्ता अवधीर्यासम् अवधीर्यास्व अवधीर्यास्म आत्मनेपदपक्षे अवधीरयीषीष्ट अवधीरयीषीयास्ताम् अवधीरयीषीरन् अवधीरयीषीष्ठाः अवधीरयीषीयास्थाम् अवधीरयीषीढ्वम् अवधीरयीषीय अवधीरयीषीवहि अवधीरयीषीमहि ततः लुङि परस्मैपदपक्षे आववधीरत् आववधीरताम् आववधीरन् आववधीरथाः आववधीरथाम् आववधीरध्वम् आववधीरम् आववधीराव आववधीराम आत्मनेपदपक्षे आववधीरता आववधीरेताम् आववधीरन्त आववधीरथाः आववधीरेथाम् आववधीरध्वम् आववधीरे आववधीरावहि आववधीरामहि तथा लृङि परस्मैपदपक्षे आवधीरयिष्यत् एवं खलु आवधीरयिष्यताम् आवधीरयिष्यन् आवधीरयिष्यः आवधीरयिष्येताम् आवधीरयिष्यत् क्षन्तव्यः आवधीरयिष्यः आवधीरयिष्यतम् आवधीरयिष्यत आवधीरयिष्यम् आवधीरयिष्याव आवधीरयिष्याम आत्मनेपदपक्षे आवधीरयिष्यत आवधीरयिष्येताम् आवधीरयिष्यन्त आवधीरयिष्यथाः आवधीरयिष्येथाम् आवधीरयिष्यध्वम् आवधीरयिष्ये आवधीरयिष्यावहि आवधीरयिष्यामहि इति इमानि तत्र रूपाणि भवन्ति। ततः अग्रे कश्चन विशेषः उच्यते। इत्यादि इति उक्तवान् खलु इतः पूर्वम् अवधीरेति इत्यादि इत्यादि नाम आदिशब्देन अत्र अन्येपि एतादृशाः धातवः प्रयोगम् अनुद्दिश्य प्रयोगानुसारेण कर्तुं शक्यते। अग्रे उच्यते अन्येत्विति व्याख्यात्र तत्र उक्तं खलु किं तदेवं बहुलमेतन्निदर्शनम् इत्यस्य कथाद्यदन्तविषयत्वमुक्त्वा मतान्तरमाह अन्येत्विति मूले उच्यते खलु किम् अन्ये तु दशगणिपाठो बहुलम् इत्याहुः नाम सर्वोऽपि दशगणिपाठः बहुलं प्रवर्तते इति भावः। अपि च किमुक्तं तेन अपठिताः अपि सौत्रलौकिकवैदिकाः बोध्याः इति व्याख्यातारं पश्यामः। भुहादिः अदादिः जुहोत्यादिः दिवादिः स्वादिः तुदादिः रुधादिः तनादिः क्रयादिः चुरादिः दशगणी तद्बहिर्भूता अपि सौत्राः जुप्रभृतयः नाम सूत्रेषु क्वचित् जु इति धातुः दृश्यते। लौकिकाः प्रेङ्खोलादयः लौकिकाः च केचन प्रेङ्खोलादयः वर्तन्ते। वैदिकाः तद्रक्षांसि रात्रिभिः असुभ्नन् किमस्ति असुभ्नन् इत्यादौ सुभ्नादयश्च सङ्गृहीताः भवन्ति इत्यर्थः। तद् मूले उक्तं तेन अपठिताः अपि सौत्रलौकिकवैदिकाः बोध्याः एके तदेव नाम जुप्रभृतयः प्रेङ्खोलादयः अपि च सृभ्न इत्यादयः अपि सङ्गृहीताः अत्र भवन्ति इति भावः। एवं खलु मतान्तरमाः अपरे त्विति अत्र अन्यविधमपि मतं वर्तते। किम् अपरे तु नवगणीपाठो बहुलम् इत्याहुः। अपरे दशगण्याः बहुलं पाठः इति न उच्यते इति न कथयन्ति परन्तु नवगणी अर्थात् भ्वादेः आरभ्य तत्र क्रयादिगणं यावदेव बहुलम् इति आहुः इति कथयन्ति अपरे केचन आचार्याः। तद् व्याख्याता तत्र कथयति
चुरादिभिन्नाः उदाहृताः ये नवगणाः तेभ्यः अपि क्वचित् स्वार्थेणिच बहुलग्रहणात् अस्मात् लभ्यते इत्यर्थः। क्व बहुलमेतन्निदर्शनम् इत्यत्र यद् बहुलग्रहणं कृतं तस्मात् लभ्यते इत्यर्थः इति केचन कथयन्ति। कथयति अग्रे, तेन अपठितेभ्यः अपि क्वचित् स्वार्थेणिच इति। नाम तेन अपठितेभ्यः अपि क्वचित् स्वार्थेणिच प्रत्ययः भवति। रामो राज्यमचीकरत् इति यथा इत्याहुः। ते तत्र कृ इति धातुः अस्ति खलु, कृ डुक्रियकरणे इति यद्यपि गणान्तरे पठितम्, अन्यस्मिन् गणे पठितः अयं धातुः, तथापि केचन अस्य नाम एतं कृ इति धातुं तत्र अपठितेभ्यः अपि क्वचित् स्वार्थेणिचं वदन्ति इति भावः खलु। इतः पूर्वं किमुक्तं नाम नवगणिपाठः बहुलमिति, नाम अन्ये तु नवगणिपाठः बहुलमित्याहुः, नाम नवगणिपाठः बहुलं प्रवर्तते। ततः तेन अपठितेभ्यः अपि क्वचित् स्वार्थेणिच् इति एतस्य कः अभिप्रायः? नाम अत्र प्रकृते चुरादिगणे कृ इति धातुः न पठितः चेदपि अत्र अपठितेभ्यः कृ इत्यादिभ्यः अपि केभ्यश्चित् णिच् प्रत्ययः भवति इति। तेन किं रामः राज्यम् अचीकरत्, नाम रामः राज्यम् अकार्षीत् इत्यर्थः। तत्र कृ धातोः स्वार्थे णिच् उक्त्वा वृद्ध्यादिकं कृत्वा कारी इति धातुं कथयन्ति केचन। अतः अत्र कारयति, कारयतः, कारयन्ति, कारयसि, कारयथः, कारयथ, कारयामि, कारयावः, कारयामः इत्येवं रीत्या तदेव लङि अचीकरत् इत्यादीनि रूपाणि कथयन्ति। अर्थः स एव अकार्षीत्, अकार्षीत् इत्यत्र यः अर्थः स एव अर्थः अत्रापि, किन्तु केचन तथा प्रतिपादयन्ति। एतादृशानां प्रयोगाणां सिद्धिम् एवञ्च कुर्वन्ति। एवं खलु। अग्रे कथयति मतान्तरमाः चुरादिभ्य एवेति। मूले चुरादिभ्यः एव बहुलं णिचित्यर्थः इत्यन्ये, अन्ये किं कथयन्ति? चुरादिभ्यः एव बहुलं णिच् भवति। अग्रे च कथयति सर्वे पक्षाः प्राचां ग्रन्थे स्थिताः। नाम मया तु प्राचां सिद्धान्ताः अत्र उच्यन्ते। एते सर्वेपि पक्षाः, भिन्नाः पक्षाः तेषां ग्रन्थे स्थिताः वर्तन्ते इति भावः इत्युच्यते। अग्रे व्याख्याता कथयति मतान्तरमाः चुरादिभ्यः इति। अग्रे कथयति वस्तुतस्तु भूवादिसूत्रे पाठेन धातुसंज्ञा इति भाष्यप्रतीकम् उपादाय सः पाठः नोपलक्षणार्थः, किन्तु यत्ता प्रतिपादनार्थः इति कैयटः आह इति कथयति। चुरादिभ्य एव इति केचन कथयन्ति खलु। तत्र उपोद्बलकत्वेन इदम् उच्यमानमस्ति। नाम भुवादिति सूत्रे पाठेन, कस्य पाठेन? प्रायः धातोः पाठेन इति चिन्तयामि। धातुसंज्ञा भवति, भू वा इत्येतादृशानां धातुसंज्ञा भवति। कथयति संज्ञा इति भाष्यप्रतीकम् उपादाय। इदानीं भाष्यप्रतीकं किम् इति एतदर्थमत्र भाष्ये कैयटेन यत्र उक्तं तत्र अवश्यं द्रष्टव्यं स्यात्। सः पाठः नोपलक्षणार्थः, नाम भू वा इत्यादि पाठः उपलक्षणार्थः नास्ति, किन्तु इयत्ता प्रतिपादनार्थः, परन्तु ईत नाम परिमाणविशेषस्य प्रतिपादनाय वर्तते। नाम भू आदिः येषां वासदृशाश्च ये धातवः तेषां धातुसंज्ञा इति भवति। एवं खलु। अथ एतादृशानाम् अन्येषामपि तत्र धातूनां ग्रहणं भवति इति वस्तुतः कथयितुं न शक्यते। परन्तु प्रकृते चुरादिभ्यः बहुलं णिच् भवति स्वार्थिकः इति केषाञ्चन मतान्तरं भवति। अग्रे कथयति व्याख्याता एवञ्च बहुलमेतन्निदर्शनमिति गणसूत्रम् अनार्षमिति शब्देन्दुशेखरे स्थितं। कैयटं मतं पुरस्कृत्य तत्र भाष्यप्रतीकादिकं नाम भाष्यप्रतिपादितं विषयञ्च पुरस्कृत्य एतद् सूत्रमेव वस्तुतः न युज्यते, अनार्षं वर्तते, प्रक्षिप्तं वर्तते, ऋषिणा न कृतं वर्तते इति शब्देन्दुशेखरे उच्यते। केन? नागेशभट्टेन।
तर्हि पश्यन्तु, व्याकरणेपि एवं प्रक्षेपः अस्ति इति बहुभिः प्रतिपाद्यते। तर्हि आन्दोलयति, प्रेङ्खोलयति इत्यादीनां का गतिः इति चेत् तेषां भिन्नप्रकारेण समर्थनं कदाचित् क्रियेत विद्वद्भिः, नाम आर्षप्रयोगाः एते इति उच्येत कदाचित्, अथवा एते प्रयोगाः तत्र तद् प्रकारान्तरेण प्रचोदरादिषु अन्तर्भावात् अथवा किमपि तथा। इदं सूत्रं तु अनार्षम् इति नागेशः प्रतिपादयति। भवतु, अयं कश्चन विचारः अत्र कृतः। अग्रे तावत् अत्र इतोपि गणसूत्रम् अग्रे भवति। किमस्ति? णिङान्निरसने इत्यस्ति। व्याख्याता कथयति गणसूत्रं स्पष्टं, नाम णिङ् प्रथमान्तम् अस्ति विधीयमानम्, अङ्गात् इति पञ्चम्यन्तम् अस्ति, निरसने इति च अर्थकथनपरकं पदं सप्तम्यन्तं भवति। कथयति अङ्गवाचकात्, नाम अत्र सूत्रार्थः अवगन्तव्यः। अङ्गवाचकात् प्रातिपदिकात् निरसनं नाम अपाकरणविशेषः इत्येतस्मिन् अर्थे णिङ् इति प्रत्ययः भवति। एवं खलु? कुतः णिङ् विहितः इति चेत् ङित्वात् आत्मनेपदप्रत्यय एव भवतु, तदर्थं णिङ् विहितः। एवं खलु? तद् मूले उच्यमानमपि अस्ति, सूत्रार्थ उच्यमानः अस्ति, अङ्गवाचिनः प्रातिपदिकात् निरसने अर्थे णिङ् स्यात्। हस्तौ निरस्यति, हस्तयते उदाहरणं दीयते। हस्तयोः अपाकरणं करोति। एवं पादयते इत्यपि अस्ति, पादौ निरस्यते, पादयते इत्यपि उच्यते। अतः हस्तयते इत्यत्र आदौ रूपाणि वदामः, तस्य लटि परस्मैपदपक्षे। आम्, हस्त एतस्मात् णिचि क्षन्तव्यं णिङि अलोपे च सति हस्ति इति धातुः सम्पद्यते। अतः परन्तु प्रकृते हस्ति इति प्रातिपदिकात् अयं णिङ् भवति। सनाद्यन्तादः इति न धातुत्वात् हस्ति इति धातुः सम्पद्यते। अस्य लटि परस्मैपदपक्षे क्षन्तव्यः। अत्र तु परस्मैपदत्वं न भवति, आत्मनेपदे एव रूपाणि भवन्ति। अतः लटि हस्तयते, हस्तयेते, हस्तयन्ते, हस्तयसे, हस्तयेथे, हस्तयद्भे, हस्तये, हस्तयावहे, हस्तयामहे। लिटि हस्तयाञ्चक्रे, हस्तयाञ्चक्राते, हस्तयाञ्चक्रिरे, हस्तयाञ्चकृषे, हस्तयाञ्चक्राथे, हस्तयाञ्चकृढ्वे, हस्तयाञ्चक्रे, हस्तयाञ्चकृवहे, हस्तयाञ्चकृमहे। भुविलिटि हस्तयां बभूव, हस्तयां बभूवतुः, हस्तयां बभूवुः, हस्तयां बभूविथ, हस्तयां बभूवथुः, हस्तयां बभूव, हस्तयां बभूव, हस्तयां बभूविव, हस्तयां बभूविम। ततः अग्रे असिलिटि हस्तयामास, हस्तयामासतुः, हस्तयामासुः, हस्तयामासिथ, हस्तयामासथुः, हस्तयामास, हस्तयामास, हस्तयामासिव, हस्तयामासिम। एवं खलु? ततः लुटि हस्तयिता, हस्तयितारौ, हस्तयितारः, हस्तयितासे, हस्तयितासाथे, हस्तयिताध्वे, हस्तयिताहे, हस्तयितास्वहे, हस्तयितास्महे। लृटि हस्तयिष्यते, हस्तयिष्येते, हस्तयिष्यन्ते, हस्तयिष्यसे, हस्तयिष्येथे, हस्तयिष्यद्वे, हस्तयिष्ये, हस्तयिष्यावहे, हस्तयिष्यामहे। ततः लोटि हस्तयतां, हस्तयेतां, हस्तयन्तां, हस्तयस्व, हस्तयेथां, हस्तयध्वं, हस्तये, हस्तयै, हस्तयावहै, हस्तयामहै। ततः लङि अहस्तयता, अहस्तयेताम्, अहस्तयन्त, अहस्तयथाः, अहस्तयेथाम्, अहस्तयध्वम्, अहस्तये, अहस्तयावहि, अहस्तयामहि। विधिलिङि हस्तयेता, हस्तयेयातां, हस्तयेरं, हस्तयेथाः, हस्तयेयाथां, हस्तयेध्वं, हस्तयेया, हस्तयेवहि, हस्तयेमहि। आशिलिङि हस्तयीशीष्ट, हस्तयीशीयास्तां, हस्तयीशीरन्, हस्तयीशीष्ठाः, हस्तयीशीयास्थां, हस्तयीशीध्वं,
हस्तयिषीय हस्तयिषीवहि हस्तयिषीमहि। लुङि अजहस्तता अजहस्तताम् अजहस्तेताम् अजहस्तन्ताम् अजहस्तन्ता मध्यमपुरुषे। अजहस्तथाः अजहस्तेथाम् अजहस्तध्वम् अजहस्ते अजहस्तावहि अजहस्तामहि। लृङि अजहस् नैव अहस्तयिष्यता अहस्तयिष्येताम् अहस्तयिष्यन्त अहस्तयिष्यथाः अहस्तयिष्येथाम् अहस्तयिष्यध्वम् अहस्तयिष्ये अहस्तयिष्यावहि अहस्तयिष्यामहि। एवमेव पादौ निरस्यति इत्येतस्मिन् अर्थे पादयते इति। अस्य नाम अत्र पाद इति प्रातिपदिकात् णि सति अल्लोपे च सति पादि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे पादयते पादयेते पादयन्ते पादयसे पादयेथे पादयध्वे पादये पादयावहे पादयामहे। लिटि पादयाञ्चक्रे पादयाञ्चक्राते पादयाञ्चक्रिरे पादयाञ्चक्रिषे पादयाञ्चक्राथे पादयाञ्चक्रिड्वे पादयाञ्चक्रे पादयाञ्चक्रिवहे पादयाञ्चक्रिमहे। भुवि लिटि पादयां बभूव पादयां बभूवतुः पादयां बभूवुः पादयां बभूविथ पादयां बभूवथुः पादयां बभूव पादयां बभूव पादयां बभूविव पादयां बभूविम। असिलिटि पादयामास पादयामासतुः पादयामासुः पादयामासिथ पादयामासथुः पादयामास पादयामास पादयामासिव पादयामासिम। ततः लुटि पादयिता पादयितारौ पादयितारः पादयितासे पादयितासाथे पादयिताध्वे पादयिताहे पादयितास्वहे पादयितास्महे। लृटि पादयिष्यते पादयिष्येते पादयिष्यन्ते पादयिष्यसे पादयिष्येथे पादयिष्यध्वे पादयिष्ये पादयिष्यावहे पादयिष्यामहे। ततः लोटि पादयतां पादयेतां पादयन्तां पादयस्व पादयेथां पादयध्वं पादयै पादयावहै पादयामहै। लङि अपादयता अपादयेताम् अपादयन्ता अपादयथाः अपादयेथाम् अपादयध्वम् अपादये अपादयावहि अपादयामहि। विधिलिङि पादयेत पादयेयातां पादयेरन् पादयेथाः पादयेयाथां पादयेध्वं पादयेय पादयेवहि पादयेमहि। आशिलिङि पादयीशीष्ट पादयीषीयास्तां पादयीषीरन् पादयीशीष्ठाः पादयीषीयास्थां पादयीषीध्वम् पादयीषीय पादयीषीवहि पादयीषीमहि। लुङि अपपादता अपपादेताम् अपपादन्ता अपपादथाः अपपादेथाम् अपपादध्वम् अपपादे अपपादावहि अपपादामहि। लृङि अपादयिष्यत अपादयिष्येताम् अपादयिष्यन्त अपादयिष्यथाः अपादयिष्येथाम् अपादयिष्यध्वम् अपादयिष्ये अपादयिष्यावहि अपादयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अयञ्च विशेषः एतत् गणसूत्रगतः भवति। अग्रे तत्र आम् गणसूत्रमेव अस्ति। तच्च गणसूत्रम् इत्थं वर्तते। श्वेताश्वाश्वतरगालोडिताह्वरकाणाम अश्वेतरेतकपोलश्च इति वर्तते। तत्र सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि व्याख्याता कथयति इदमपि गणसूत्रं श्वेताश्वादीनामिति मूले उक्तं खलु। श्वेताश्वादीनां चतुर्णां के ते चत्वारः श्वेताश्व प्रथमः द्वितीयः अश्वतर तृतीयः आलोडित चतुर्थः आह्वरक एतेषाम् इतरेतरयोगद्वन्द्वः वर्तते। श्वेताश्वतरा नैव श्वेताश्वतरगालोडित आह्वरकाणां षष्ठीबहुवचनान्तम् कथयति अग्रे येषाम् इत्यर्थः। अश्वादयः मूले उक्तं खलु तत्र अश्वादयः श्वेताश्वादीनां चतुर्णाम् अश्वादयः लुप्यन्ते इत्युच्यते।
एतेषां लोपः भवति। एतेषु शब्देषु ये अश्वादयः वर्तन्ते ते के तद् कथयति व्याख्याता। श्वेताश्वशब्दे अश्वशब्दः, अश्वतरशब्दे तरशब्दः, गालोडितशब्दे इतशब्दः, आफरकशब्दे कशब्दः लुप्यन्ते नाम एते कशब्दश्च लुप्यन्ते नाम एतेषां लोपः भवति इति भावः। णिञ्च धात्वर्थे णिञ् चेति व्याख्याता कथयति चकारलभ्यमिदं धात्वर्थे इति प्रातिपदिकात् धात्वर्थे इत्यतस्तदनुवर्तते इति वर्तते। निरसने इति निवृत्तम् इति भावः। निरसने इति अत्र न सम्बध्यते इत्यस्ति। एवं तर्हि प्रकृते अग्रे उदाह्रियते किं श्वेताश्वम् आचष्टे, श्वेतश्चासो अश्वश्च श्वेताश्वः तम् आचष्टे तेन अतिक्रामति वा, पूर्वं गणसूत्रं पठितं खलु अर्थविधायकं, श्वेतयते इत्यस्ति। तत्र श्वेताश्वशब्दात् णिङ् भवति, अश्वशब्दस्य लोपः भवति। श्वेत णिङ् श्वेत इ अलोपः, पुनः श्वेत इत्यत्र अकारस्यापि, अतः श्वेती इति धातुः सम्पद्यते। णिङन्तम् अतः आत्मनेपदे एव रूपाणि भविष्यन्ति। अतः लटि श्वेतयते श्वेतयेते श्वेतयन्ते श्वेतयसे श्वेतयेथे श्वेतयध्वे श्वेतये श्वेतयावहे श्वेतयामहे। लिटि श्वेतयाञ्चक्रे श्वेतयाञ्चक्राते श्वेतयाञ्चक्रिरे श्वेतयाञ्चकृषे श्वेतयाञ्चक्राथे श्वेतयाञ्चकृड्वे श्वेतयाञ्चक्रे श्वेतयाञ्चकृभे श्वेतयाञ्चकृमहे। भुविरिडि श्वेतयां बभूव श्वेतयां बभूवतुः श्वेतयां बभूवुः श्वेतयां बभूविथ श्वेतयां बभूवथुः श्वेतयां बभूव श्वेतयां बभूव श्वेतयां बभूविव श्वेतयां बभूविम। ततः अग्रे आम् असिलिटि श्वेतयामास श्वेतयामासतुः श्वेतयामासुः श्वेतयामासिथ श्वेतयामासतुः श्वेतयामास श्वेतयामास श्वेतयामासिव श्वेतयामासिम। लुटि श्वेतयिता श्वेतयितारौ श्वेतयितारः श्वेतयितासे श्वेतयितासाथे श्वेतयिताध्वे श्वेतयिताहे श्वेतयितास्वहे श्वेतयितास्महे। लृटि श्वेतयिष्यते श्वेतयिष्येते श्वेतयिष्यन्ते श्वेतयिष्यसे श्वेतयिष्येथे श्वेतयिष्यध्वे श्वेतयिष्ये श्वेतयिष्यावहे श्वेतयिष्यामहे। ततः आम् लोटि श्वेतयतां श्वेतयेतां श्वेतयन्तां श्वेतयस्व श्वेतयेथां श्वेतयध्वं श्वेतयै श्वेतयावहै श्वेतयामहै। लोटि लोटि अधुना लङि अश्वेतयता अश्वेतयेताम् अश्वेतयन्ता अश्वेतयथाः अश्वेतयेथाम् अश्वेतयध्वम् अश्वेतये अश्वेतयावहि अश्वेतयामहि। ततः आशीर्लिङि विधिलिङ्गयुक्तानि आशीर्लिङि श्वेतयीषीष्ट श्वेतयीषीयास्तां श्वेतयीषीरन् श्वेतयीषीष्ठाः श्वेतयीषीयास्थां श्वेतयीषीढ्वं श्वेतयीषीय श्वेतयीषीवहि श्वेतयीषीमहि। ततः लुङि अशिश्वेतता अशिश्वेतेताम् अशिश्वेतन्ता अशिश्वेतथाः अशिश्वेतेथाम् अशिश्वेतध्वम् अशिश्वेते अशिश्वेतावहि अशिश्वेतामहि। लृङि अश्वेतयिष्यता अश्वेतयिष्येताम् अश्वेतयिष्यन्ता अश्वेतयिष्यथाः अश्वेतयिष्येथाम् अश्वेतयिष्यध्वम् अश्वेतयिष्ये अश्वेतयिष्यावहे वहि अश्वेतयिष्यावहि अश्वेतयिष्यामहि इति अत्र रूपाणि भवन्ति। अग्रे दत्तवान् अश्वतरमाचष्टे अश्वयते इति। अश्वतरः नाम न अश्वः न च गर्दभः, अनश्वः इति भावः। तर्हि अत्रापि अश्वतर इति प्रातिपदिकात् णिङि प्रकृतगणसूत्रेण णिङि, अपि च केन सूत्रेण गालोडिताह्वरकाणाम् अश्वतरे तकलोपश्च। एवं खलु सूत्रे एव शब्दाः निर्दिष्टाः, तेषां शब्दानां च किं किं लुप्यते इत्यपि सूत्रे एव उक्तं वर्तते। अतः
एतेन सूत्रेण णिङि तर इत्येतस्य लोपः भवति, अश्व इत्येव अवशिष्यते। अश्व इत्येतस्मात् णिङि अलोपे च सति तत्र अश्वी इति धातुः सिद्धः भवति। अत्रापि णिङन्तत्वम् अस्ति इति कृत्वा आत्मनेपदपक्षे एव रूपाणि अत्र भविष्यन्ति। अतः तत्र अश्वयते, अश्वयेते, अश्वयन्ते, अश्वयसे, अश्वयेथे, अश्वयध्वे, अश्वये, अश्वयावहे, अश्वयामहे इति लिटि लटि रूपाणि भवन्ति। लिटि अश्वयाञ्चकार नैव अश्वयाञ्चक्रे, अश्वयाञ्चक्राते, अश्वयाञ्चक्रिरे, अश्वयाञ्चकृषे, अश्वयाञ्चक्राथे, अश्वयाञ्चकृड्भे, अश्वयाञ्चक्रे, अश्वयाञ्चकृवहे, अश्वयाञ्चकृमहे। ततः भूलिटि अश्वयां बभूव, अश्वयां बभूवतुः, अश्वयां बभूवुः, अश्वयां बभूविथ, अश्वयां बभूवथुः, अश्वयां बभूव, अश्वयां बभूव, अश्वयां बभूविव, अश्वयां बभूविम। असिलिटि अश्वयामास, अश्वयामासतुः, अश्वयामासुः, अश्वयामासिथ, अश्वयामासथुः, अश्वयामास, अश्वयामास, अश्वयामासिव, अश्वयामासिम। ततः तत्र लुटि अश्वयिता, अश्वयितारौ, अश्वयितारः, अश्वयितासे, अश्वयितासाथे, अश्वयिताद्भे, अश्वयिताहे, अश्वयितास्वहे, अश्वयितास्महे। लृटि अश्वयिष्यते, अश्वयिष्येते, अश्वयिष्यन्ते, अश्वयिष्यसे, अश्वयिष्येथे, अश्वयिष्यद्भे, अश्वयिष्ये, अश्वयिष्यावहे, अश्वयिष्यामहे। लोटि अश्वयताम्, अश्वयेत, अश्वयताम्, अश्वयेताम्, अश्वयन्ताम्, अश्वयस्व, अश्वयेथाम्, अश्वयध्वम्, अश्वयै, अश्वयावहै, अश्वयामहै। लङि आश्वयत, आश्वयेताम्, आश्वयन्त, आश्वयथाः, आश्वयेथाम्, आश्वयध्वम्, आश्वये, आश्वयावहि, आश्वयामहि। विधिलिङि अश्वयेत, अश्वयेयाताम्, अश्वयेरन्, अश्वयेथाः, अश्वयेयाथाम्, अश्वयेध्वम्, अश्वयेय, अश्वयेवहि, अश्वयेमहि। ततः आशीर्लिङि अश्वयिशीष्ट, अश्वयिषीयास्ताम्, अश्वयिषीरन्, अश्वयिशीष्ठाः, अश्वयिषीयास्थाम्, अश्वयिषीढ्वम्, अश्वयिषीय, अश्वयिषीवहि, अश्वयिषीमहि। लुङि आशश्वत, आशश्वेताम्, आशश्वेताम्, आशश्वन्त, आशश्वथाः, आशश्वेथाम्, आशश्वध्वम्, आशश्वे, आशश्वावहि, आशश्वामहि। लृङि आश्वयिष्यत, आश्वयिष्येताम्, आश्वयिष्यन्त, आश्वयिष्यथाः, आश्वयिष्येथाम्, आश्वयिष्यध्वम्, आश्वयिष्ये, आश्वयिष्यावहि, आश्वयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति गोलोडितं वाचां विमर्शः। क्षन्तव्य गालोडितं वाचां विमर्शः व्याख्याति विवेचनम् इत्यर्थः। गालोडितम् इत्यस्य को अर्थः वाचां विमर्शः, वाणीनां विवेचनम् इति भावः। अतः गालोडित इति प्रातिपदिकात् प्रकृतगणसूत्रेण णिङ् प्रत्ययः, ततश्च णिङि सति त इत्येतस्य लोपः भवति। गालोडि इ इति भवति, नैव त इत्यस्य न इत इत्यस्य लोपः भवति प्रकृतसूत्रेण। इतः तर इतकश्च, तर इत क इत्येतस्य तु अग्रे आगमिष्यति। इत इति वा एवमेव इत इत्येतस्य लोपः भवति। अग्रिमम् उदाहरणं तत्र नैव तथा नासीत् खलु विग्रहः। कथं तत्र सूत्रार्थः कः अस्ति? गालोडितशब्दे इतशब्दः, एवम् अग्रे आफरक् इति आगमिष्यति तस्य क शब्दे। आम्, अत्र तु इत इत्येतस्यैव लोपः भविष्यति। क्व गालोडित इति। तर्हि गालोडित इत्यत्र इत इत्येतस्य लोपः कृतः चेत् किम् अवशिष्टं? गालोड् इति अवशिष्टं। ततः णिङि गालोडि इति धातुः भवति वा न वा? गालोडि इति धातोः
लटि अत्रापि णिङः ङित्वात् आत्मनेपदरूपाणि एव गालोडयते गालोडयेते गालोडयन्ते गालोडयसे गालोडयेथे गालोडयध्वे गालोडये गालोडयावहे गालोडयामहे एवं खलु लिटि गालोडयाञ्चकार गालोडयाञ्चक्रतुः नैव आत्मनेपदेव गालोडयाञ्चक्रे गालोडयाञ्चक्राते गालोडयाञ्चक्रिरे गालोडयाञ्चकृषे गालोडयाञ्चक्राथे गालोडयाञ्चक्रिड्ढे गालोडयाञ्चक्रे गालोडयाञ्चकृवहे गालोडयाञ्चकृमहे आमन्तत्वे लब्धे सति भू अपि च अस् इत्यनयोः अपि अनुप्रयोगः भवत्येव खलु अतः गालोडयां बभूव गालोडयां बभूवतुः गालोडयां बभूवुः गालोडयां बभूविथ गालोडयां बभूवथुः गालोडयां बभूव गालोडयां बभूव गालोडयां बभूविव गालोडयां बभूविम समीचीनं ततः आम् तत्र असिलिटि गालोडयामास गालोडयामासतुः गालोडयामासुः गालोडयामासिथ गालोडयामासथुः गालोडयामास गालोडयामास गालोडयामासिव गालोडयामासिम लुटि गालोडयिता गालोडयितारो गालोडयितारः गालोडयितासे गालोडयितासाथे गालोडयिताध्वे गालोडयिताहे गालोडयितास्वहे गालोडयितास्महे लृटि गालोडयिष्यते गालोडयिष्येते गालोडयिष्यन्ते गालोडयिष्यसे गालोडयिष्येथे गालोडयिष्यध्वे गालोडयिष्येथे गालोडयिष्यध्वे गालोडयिष्ये गालोडयिष्यावहे गालोडयिष्यामहे लोटि गालोडयतां गालोडयेतां गालोडयन्तां गालोडयस्व गालोडयेथां गालोडयध्वं गालोडयै गालोडयावहै गालोडयामहै ततः लङि अगालोडयता अगालोडयताम् अगालोडयन्ता अगालोडयथाः अगालोडयेथाम् अगालोडयध्वम् पुनः वदामि प्रथमपुरुषे अगालोडयता अगालोडयेताम् अगालोडयेताम् अगालोडयन्ता अगालोडयथाः अगालोडयेथाम् अगालोडयध्वम् अगालोडये अगालोडयावहि अगालोडयामहि ततः आशीर्लिङि गालोडयेता गालोडयेयातां गालोडयेरन् गालोडयेथाः गालोडयेयाथां गालोडयेध्वं गालोडयेया गालोडयेवहि गालोडयेमहि लृङि गालोडयीशीष्ट गालोडयीषियास्तां गालोडयी क्षन्तव्य आशीलिङि गालोडयीशीष्ट गालोडयीषियास्थां गालोडयीषीरन् गालोडयीशीष्ठाः गालोडयीषियास्थां गालोडयीषीध्वम् गालोडयीषीय गालोडयीषीवहि गालोडयीषीमहि ततः लुङि अजगालोडता अजगालोडेताम् अजगालोडन्ता अजगालोडथाः अजगालोडेथाम् अजगालोडध्वम् अजगालोडे अजगालोडावहि अजगालोडामहि ततः लृङ्लकारे अगालोडयिष्यता अगालोडयिष्येताम् अगालोडयिष्यन्ता अगालोडयिष्यथाः अगालोडयिष्येथाम् अगालोडयिष्यध्वम् अगालोडयिष्ये अगालोडयिष्यावहि अगालोडयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति इदानीम् अग्रे एकं प्रातिपदिकम् इतोपि अत्र अवशिष्यते तदेव तत्र किमुक्तं क इत्येतस्य नाम आह्वरक इत्येतस्य क इत्येतस्यापि लोपः भवति शब्दः कः अस्ति आह्वरक इत्येतस्य क शब्दस्य लोपः भवति किम् अवशिष्यते आह्वर इति अवशिष्यते ततः णिङि अलोपे च सति आह्वरि इति रूपं भवति आह्वरि इत्येतस्य लटि आह्वरयते आह्वरयेते आह्वरयन्ते आह्वरयसे आह्वरयेथे आह्वरयध्वे आह्वरये आह्वरयावहे आह्वरयामहे समीचीनं लिटि आह्वरयाञ्चक्रे आह्वरयाञ्चक्राते आह्वरयाञ्चक्रिरे आह्वरयाञ्चकृषे आह्वरयाञ्चक्राथे आह्वरयाञ्चक्रिड्ढे आह्वरयाञ्चक्रे आह्वरयाञ्चकृवहे आह्वरयाञ्चकृमहे भूलिटि आह्वरयां बभूव आह्वरयां बभूवतुः आह्वरयां बभूवुः आह्वरयां बभूविथ आह्वरयां बभूवथुः आह्वरयां बभूव आह्वरयां बभूव आह्वरयां बभूविव आह्वरयां बभूविम असिलिटि आह्वरयामास आह्वरयामासतुः आह्वरयामासुः आह्वरयामासिथ आह्वरयामासथुः आह्वरयामास
आह्वरयामास आह्वरयामासिव आह्वरयामासिम। ततः लुटि आह्वरयिता आह्वरयितारौ आह्वरयितारः आह्वरयितासे आह्वरयितासाथे आह्वरयिताद्भे आह्वरयिताहे आह्वरयितास्वहे आह्वरयितास्महे। लृटि आह्वरिष्यते आह्वरिष्येते आह्वरिष्यन्ते आह्वरिष्यसे आह्वरयिष्येथे आह्वरयिष्यद्भे आह्वरयिष्ये आह्वरयिष्यावहे आह्वरयिष्यामहे। ततः लोटि आह्वरयताम् आह्वरयेताम् आह्वरयन्ताम् आह्वरयस्व आह्वरयेथाम् आह्वरयध्वम् आह्वरये आह्वरयावहे आह्वरयै आह्वरयावहै आह्वरयामहै। लङि आह्वरयत आह्वरयेताम् आह्वरयन्त आह्वरयथाः आह्वरयेथाम् आह्वरयध्वम् आह्वरये आह्वरयावहि आह्वरयामहि। विधिङि आह्वरयेत आह्वरयेयाताम् आह्वरयेरन् आह्वरयेथाः आह्वरयेयाथाम् आह्वरयेध्वम् आह्वरयेय आह्वरयेवहि आह्वरयेमहि। आशीर्लिङि आह्वरयीशिष्ट आह्वरयिशीष्ट आह्वरयिषीयास्ताम् आह्वरयिषीरन् आह्वरयिषीष्ठाः आह्वरयिषीयास्थाम् आह्वरयिषीढ्वम् आह्वरयिषीय आह्वरयिषीवहि आह्वरयिषीमहि। लुङि आजह्वरत आजह्वरेताम् आजह्वरन्त आजह्वरथाः आजह्वरेथाम् आजह्वरध्वम् आजह्वरे आजह्वरावहि आजह्वरामहि। लृङि आह्वरयिष्यत आह्वरयिष्येताम् आह्वरयिष्यन्त आह्वरयिष्यथाः आह्वरयिष्येथाम् आह्वरयिष्यध्वम् आह्वरयिष्ये आह्वरयिष्यावहि आह्वरयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे केचन अत्र विशेषाः सन्ति, तान् विशेषान् वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते चुरादिप्रकरणस्यास्य षट्पञ्चाशः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।